श्री सचिदा नन्द सद्गुरु साईनाथ महाराज की जयघन पञ्चारती बाबा सि आरति करोति करोति उठा उठा बान्धव हार माधव ीर माधव बाहु हा र माधव करोणी आमाना बाहु गम्भीर हे ध्यान सायन्ते ध्यान बाहु गम्भीर हे ध्यान कृष्णनाथा दत्त सायि चलो चित्त तु देवाय चित्त बाबा पाये चलो चित्त तु देवाय आरति साये बाबा सौख्यदातार देवा चरण जातरे जावा

वि शिरनार बाबा कलि उ अवतार स्वगुण पर ब्रह्म साचार अवतीर्ण स्वमी दत्तम्बर दत्तम्बर र साये बाबा आठा दिवसा गुरुवाे परे देवा रे प्रभुपदपाया भया रे भया वारे आरति साये बाबा साधानि द्रव्यठे रणरजसेवा जागणे देवाता तुम्भावादिदेवा देवाधिदेवा आरति सायि वा इच्छितादिन जातक तिरुमलतोयानि दशोक

तो ये माते ग्वाले जाते कान्हा हे तो लाविसने जभजे लाविस नाना लीला शंकर रूपाने हरसे दिनंते तो संकट दिन रजने दया देव जरे देव दत्ता वधो काहो साहे अवधो का छोडुर करत व चरणे देवी तो माथा जय देव, जय देव, जय देव अस्मरो भेकेया दर्शनं त्वदिधले सौनयनि रसुनिया तदभै तां घालविरे गोमे तं का बन्दा त्रांते उतरिले गोमेनावंशे जन्मने धोका तारि हाले जयदेव जयदेव दत्ता अवधुता हो साए अवधुता जोडुन करतव चरणे ठेवे तो माथा जय देव जय देव वेदन तत्विंदु यवना का धाला पुनरव्यन देहसी प्रेमा में तो हिंदु यवनाये कात्म्मा व्यापक साये जय देव, देव जय देव णि मावे सत्कृते सङ्घटनिरसावेशिलधरिते त्वद्य च कृष्णाने गावे जय देव जय देव दत्तावधूतारो साये अवधूता जोडु करत्व चरणीविमाधा जय देव जय देव शिरडि माधे पुरा गा बाबार मार मा भक्ति चन्द्रभागा बा पुण्डली कदा पुण्डली कदा बा पुण्डली कदागा राजना गु बाबा बन्धना से वंदना करो बाबा श्रीवन्दना धनू मने बाबा पाव माधे आये पाव माधेराये लावधे रायेटाङ्गन वन्देन चरणी पायनरूप प्रेमेण लिङ्गेण आनन्द पूजन भवे न मने

राम राम नारायणं कृष्णरामोधरं वासुदेवं हरे हृधरं पामवं गोपिकालवं नायकं रामनवं हरे हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे श्री गुरुदेव दत्त हरि ओं यते नय नमयन्तदेवास्ता धर्मान्य धर्म्यासन् देहनागम् यत्र पूर्वे साध्यासन्धिदेवाः ॐ राजाधिराजाय प्रसह्य साहिने नमो वै श्रवणाय गुरुमहे मे गाम कामान मय्या कामेश्वरौ वै श्रवणो ददातु कुरे वै श्रवणाय महाराजाय नमः ॐ स्वसी भो राज्यं भोजम् स्वराज्यं वैराज्यं पारवेष्ट्यं राज्यम् महाराजमाधिपत्यमयम् समन्दभर्यात् ईशात् सार्वभौम सार्व विश्वान्ता धा राधा पृथिव्य समुद्रर्यन्ताय एकराष श्लोक भीतोदः परवेष्टार भरतस्या सङ्ग्रहे आवीक्षतस्य काम प्रेर् विश्वे देवा सभासदयिते श्रीनारायण वासुदेवाय सचिदानन्द सद्गुरु सायिनाहारादके जये अनन्ता तुलादे कसेरे स्वाभावे अनन्ता तुलादे कसेरे न भावे अनन्तांसा शिरे शिष गाता नमस्कार साष्टाङ्क शी सायिनादा स्मरावे मणि त्वधानित्यभावे पुरावे तर्हि भक्तिसा स्वभावे जगाता रुणि मायताता नमस्कार साष्टाङ्गी सायि नासे सदा भजा सन्त लीला दिसे या ज्ञ लोका जनाला परि यन्तरि ज्ञान कैवल्यदाता नमस्कार साष्टाङ्गी सायि गराला दला जहामानवाचा दरा सार्धका सा धनी भूतसा ध नमस्कार प्रेमा गराया नमस्कार साष्टाङ्गा दरा वे करिसा नलवाद्य दरा वे अमा धन्य चुम्बोनिगाला गाल प्रेमे मुखी गालप्रेमे कराग्रासा नमस्कारसाङ्गश्री सायि माता दुराधिकजा परावन्दृता ते दुराधिकजा समाना द्वरे ते प्रयागालितिरथे पथेन प्रभोता नमस्कार साष्टाङ्गी सायिना पदापाहता गोपबाले सदा रङ्गले चेत् स्वरूपे मिलाले करे रास क्रीडा सवे कृष्णनाथा नमस्कार साष्टाङ्गे सायिनाथा तुलामागतो मागने कद्यावे राजोणित दीनाद्यन्तभावे कवि मोही राजातारि आता नमस्कार सष्टाङ्गता ऐ सायै वा सायि दीनम्बरा पक्षय रूपवतारा कर्म हि व्यापकतो धृतितारा ल नदि तुङ्गलप्राशे निद्रा माहुरदेशे ऐसाये वा जोडे लोप वामकरे त्रिशोलमरोधारे भक्ता भरद सदा सुखकारे देशल मोक्ते ऐसाये वा शोभ तो माध साए पर तुझाया ध्याने लक्ष्य जन्ते सदनी लक्ष्मी वात करे दिन रे रास संकट मारु ऐसा क्या परि ध्यान तुझे गुरुराया दृश्यकरे नयनाया पूर्णानन्ददुगे एकायासी हरिगुणराया वै साये वायि दिगङ्करा अक्षय रूपवतारा तरवहि व्यापकतु श्रुतिसारा अनुसया त्रिकुमारा बाबाये स्वरूपं सिदानन्दकन्दं जगत्सम्भवस्थानसंहारयितुं स्वभे चयामानु सन्दर्शयन्तं नमामीश्वरं सद्गुरुं सायिनाथं भवद्वान्दविधवं समार्दण्डमिड्यं मनोवागती मुनिर्ध्यानगम्यम् जगद्व्यापकं निर्मलं निर्गुणं त्वं नमामि स्वरं सद्गुरुं सायिनाथवा शास्त्राविनं दीर्घमप्यप्रियन्तं करुं कल्पवृक्षाधिकं साधयन्तं नवामीश्वरं स सा गुरुं सायिनाथं सदा कल्पवृक्षस्य तस्यादि मूले भवनुभावबुद्ध्या सपर्यादि सेवां दृढां प्रदन्तम् नमामेश्वरं सद्गुरुं सायिनाथम् अनेका विलासे श्रुतातर्गरीलाविलासे नमावेशानस्वत्र भावम् अहं भावहीनां प्रसन्नात्मभावम् नमामेश्वरं सद्गुरुं सायिनाथम् समेश्व श्रमारा कृतं सन्न मध्ये जामोदं भक्तभदर प्रदन्तम् नमामीश्वरं सद्गुरुं सायिनाथम् अजन्माद्यमेकं परब्राह्म साक्षात् स्वयं सम्भवम राममेवावतीर्णम् भवद्दर्शनार्थं पुनीता प्रभोहम् गुरुम् सायिनाथ श्री साईश कृपा निल गुरुणा सर्वार्धसिद्ध प्रद युष्मत्पाद प्रभावमतुलम् सद्भक्त्या शरणं मृताञ्जलिपुटा सम्प्रार्पितोऽस्मि प्रभो श्रीमत् सायि परेशपाद

स्वच्छाय याता भवपाकरोतु उपासना तसायि नाथ स्वैर्मयोपासनिना सुतस्व रमे मनोन्मेधवपाधयुग्मे भृङ्गो यथाब्दे मकरन्धलुब्धः अनेकजन्मार्जित पाप संशयो वे भवत्पादरोद दर्शनात् क्षमस्व सर्वानपराधपुञ्जकान् प्रसीद साई सगुरोदया श्री साई नाथ चरणामृतबोधचेत्तास्तसेवनरता सततञ्जभक्त्या संसार जन्यदुरितो धनिर्गतास्ते कैवल्यथा परमम् समवाप्नुवन्ते सूत्रमेतत्पठेद्भक्त्या यो नरसन्मना सदा सद्गुरु साईनाथस्य कृपा पात्रम् भवे ध्रुवम् करचरण कृतं वा कायजम् गर्मजं वा श्रवणयजं वा मानसं वा पराध विहितम् विहितं वा सर्वमे जय जय करुणाधे श्री प्रभो साईनाथ श्री साईनाथ महाराज की जय न्द सद्गुरु साईनाथ महाराज की जय